श्रीमच्चन्दन चर्चितो जलवपो शुक्लाम्बरा मल्लिका मालालंकृत कुंडला परविलसन मुक्तावली शोभिता सर्वज्ञान निदान पुस्तकधरा रुद्राक्ष मालाकरा वाग्देवी वदनम्बुजे बसतु मे त्रैलोक्यमता चिरम् मुखं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ ज्येष्ठ कृष्ण एकादशी कथा। अपरा एकादशी कथा। युधिष्ठिर उवाच ज्येष्ठस्य कृष्णपक्षे तो किं नाम एकादशी भवेत् श्रोतुमिच्छामि माहात्म्यं तद्वदस्यो जनार्दनः। श्रीकृष्ण उवाच साधु पृष्ठत्वया राजन् लोकानां हितकाम्यः बहुपुण्यप्रदा वैसा महापातकनाशिनी अपरा नाम राजेन्द्र अपार फलदायिनी लोके प्रसिद्धतां याति अपरां यस्तु सेवते वर्महत्य विभूतोऽपि गोत्रः भूणः तथा परापवाद तथा परस्त्रीरसिकोऽपि च अपरा सेवनद्राजन् विपाप्मा भवति ध्रुवं कूटसाक्ष्यं मानकूटं तुलाकूटं करोति य कूटवेदं पठेत् विप्रः कूटशास्त्रं करोति च ज्योतिषी कूटगणकः कूटायुर्वेदकोऽभिषक् कूटसाक्षी समाहूयते विज्ञानरकौकश अपरा सेवनद्राजन् पापमुक्ता भवन्ति ते। क्षत्रिये छत्रधर्मयस्त्यक्त्वा युद्धाय पलायते स याति नरकं घोरं स्वीयधर्म बहिष्कृतः अपरा सेवनद्राजन् पापं त्यक्त्वा दिवं भजेत् विद्धम् अदितेय शिष्यो गुरुनिन्दा करोति वै महापातकयुक्तोऽपि निरायं यति दारुणम् अपरा सेवनात्सोऽपि सद्गति प्रापयन् नरः अपरा महिमानं तु शृणुं राजन् वदाम्यहम् पुष्करातीर्थे स्नात्वा कार्तिकेयं यत् फलं लभेत् गंगायां पिण्डदानेन पितॄणां तृप्तिरो यथा सिंहास्थितो देवगुरौ गौतमी स्नानतो नरः यत् फलं समाप्नोति कुम्भे केदारदर्शनात् बदर्यशर्म यात्रायां तत्तीर्थः सेवनादपि यत् फलं समाप्नोति कुरुक्षेत्रे रविग्रहे गजाश्व हेमदानानि यज्ञे कृष्णसुवर्णदः यत् फलं समाप्नोति अपराया वर्तन् नरः अर्धपरुषितं गां दत्त्वा सुवर्णं वसुधां तथा नरस्तत्फलमाप्नोति अपरा वर्तसेवनात् पापदुर्मकुठारोऽयं पापेन धनदवानलः पापान्धकार सूर्योऽयं पापसारङ्गकेसरी बुद्बुदा इव तोयेषु पुत्तिका इव जन्तुषु जायन्ते मरणायैव एकादश्यं व्रतं विनः अपरां समुपस्यैव पूजयित्वा त्रिविक्रमं सर्वपापविनिर्मुक्तो विष्णुलोकं वर्जन् नरः लोकानां चैतार्थाय तवाग्रे कथितं मया पठनात् श्रवणाद्राजन् सर्वपापै परमुच्यते इह लोके सुखं भुक्त्वा मृत्वा सत्ये पुरे वसेत्। जय जय श्री भविष्योत्तर पुराणे श्रीकृष्ण अर्जुन संवादे ज्येष्ठ कृष्ण एकादश्यम् अपरा महात्म्यं सम्पूर्णम्। उपनयतु मङ्गलं वा सकल जगन्मङ्गलालये श्रीमन् दिनकर किरण निबोधिता नवनलिनदल निवेक्षण कृष्ण काले वर्षतु पर्जन्य पृथ्वी शस्यशालिनी देशोऽयं क्षोभरायितो निर्भया देशोऽयं क्षोभरायितो ब्रह्मणा सन्तु निर्भया अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः निर्धनः सदनः सन्तु जीवन्तु शरणं शतम्
यं वर्मा वरुणेन्द्र रुद्रमरुतास्तुन्वन्ति दिव्यस्तवैर् वेदैः सङ्गपदः कर्मोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ओम श्री कृष्णार्पणमस्तु। हरे नमः।